హరి ఓం శ్రీమన్నారాయణేము తొంభై మూడవ దశకము ఇరువది నాలుగు మంది గురువులు బంధు స్నేహం విజ్యాం బంధుస్ తవహి ఉపవత్ కరుణయాత్మాం త్యక్ सर्वं त्यक्त्वा त्यक्वाचरेयं सकलमपि जगद्वीक्ष्य मायाविलासं सकलमपि जगद्वीक्ष्य मायाविलासं नानात्वात् भ्रान्तिजन्यात् नानात्वात् भ्रान्तिजन्यात् सति खलु गुणदोषावबोधे विधिर्वा सति खलु गुणदोषान् बोधे विधिर्वा व्यासेधो वा कथं तौ व्यासेधो वा कथं तौ त्वयि निहितमतेर्वीत वैषं य बुद्धे त्वयि निहिविहितमेर्वीत निहितमतेर्वीता निहितमतेर्वीत वैषम्य बुद्धे बन्धुस्नेहं विजह्याम् तव हि करुणया त्वयुपावेशितात्मा सर्वं त्यक्त्वा सकलमपि जगद्वीक्षमायाविलासम् नानाद्वा तु भ्रान्ति सति खलु गुणदोषा विधीर्वा व्यासे लो वा कथं तौ त्वयि निहितमतेर्वितवैषम्यबुद्धेः क्षुतृष्णा लोपमात्रे तृष्णा लोकमात्रे लोपमात्रे लोपमात्रे सतत कृतधियो सतत कृतधियो जन्तवः सन्त्यनन्ताः जन्तव सन्त्यनन्ताः तेभ्यो विज्ञानवत्वात् तेज्यो विज्ञानवत्वात् पुरुषैः पुरुषैः वरस्तज्जनैर्दुर्लभैव वरस्तज्जनैर्दुर्लभे वा दुर्लभैव दुर्लभैव तत्राप्यात्यात्मनः स्यात् तत्राप्यात्मनात्मनः स्यात् सुहृदपि च सुहृदपि च रिपुर्यस्त्वयि न्यस्तचेताः रिपुर्यस्त्वयिनस्त्यचेताः तापोचित्ते रूपायं तापोचित्ते रूपायं स्मरति स हि सुहृत् मरति स हिस्रहृतो स्वात्मवैरी ततोऽन्यः स्वात्मवैरी ततोऽन्यः क्षुरुतृष्णा लोपमात्रे सततकृतधियो कृत तेभ्यो विज्ञानवत्वात् पुरुषयिह वरस्तज्जनेर्दुर्लभैव तत्राभ्यासमात्मनः स्यात् सुहृदपि च रिपुर्यस्त्वन्यस्तचेताः तापोचित्ते रूपायम् स्मरति सैः सुहृत् स्वात्मरी त्वत्कारुण्ये प्रवृत्ते त्वत्कारुण्ये प्रवृत्ते कई बहि कवि नही, नही। गुरुर्लोक वृत्ते भूमि गुरुर्लोक वृत्ते भूमन सर्वा क्रांता भूमिर्न चलती सर्वाक्रान्तापि भूमिर्महि चलति ततः सत्क्षमां शिक्षयेयम् ततः सक्षमां शिक्षयेयं गृह्णीयामि सतत्तद्विषये गृह्णीयामि सततद्विषयं परिचयेप्यप्रसक्ति क्तिं समीरात् परिचयेप्य प्रसक्तिं समीरात् व्याप्तत्वं चात्मनो मे व्याप्तत्वं चात्मनो मे गगनगुरुवशाद्भातु निर्लेपता च गगनगुरुवसाद् निर्लेपता च त्वत्कारुण्ये प्रवृत्ते कैव नहि गुरुर्लोकवृत्तेऽपि भूमन् सर्वाक्रान्तापि भूमिर्न हि चलति ततः सत् क्षमां शिक्षयेयम् गृह्णीयामि सतद्विषयं परिचयेप्य प्रसक्तिं समीरात् व्याप्तत्वं चात्मनो मे गगनगुरुवशाद्भातु निलेपता च स्वच्छस्यां पावनोऽहम् स्वच्छ स्वां पावनोऽहं मधुर उदकवत् वह्निवन्मास्म गृह्णाम् मधुरमुदकवतु वह्निवस्मा वक्निवन्मा स्म गृह्णा सर्वान्नीनोऽपि दोषम् सर्वाणि नोऽपि दोषं तरुषु तमिव माम् तरुषुतमिव मां सर्वभूतेष्ववेयां सर्वभूतेष्ववेयां पुष्टिर्नष्टिः कलानां पुष्टिर्नष्टिः कलानां शशि न इव शशि न इव तनोर्नात्मनोऽस्तीति विद्याम् तनोर्नात्मनोऽस्थितिविद्यां तोयादिव्यस्तमार्ताण्डवदपि च तोयादि वद वदसि वदसि च मार्ताण्डवदपि च मार्ताण्ड वदपि च तनुष्वेकतां त्वत्प्रसादात् तनुष्वेकतां त्वत्प्रसादात् स्वच्छस्यां पावनोऽहं मधुर उदकवत् वह्निवन्मास्म गृह्णाम् सर्वा निनोऽपि तरुषुतमिव मां सर्वभूतेष्ववेयाम् पुष्टिर्नष्टिः कलानां शशि न इव तनोर्नात्मनोस्थितिविद्याम् तोयादिव्यस्तमार्ताण्डवदपि च तनुष्वेकतां त्वत्प्रसादात् स्नेहाद्व्याधात्तपुत्र स्नेहाद्व्यादात्तपुत्र स्नेहा प्रणयमृता प्रणयमृता कपोतायितो मास्म भूवम् कपोतायितो मास्म भूवम् प्राप्तं प्राश्नन् सहेय प्राप्तम् प्रश्नं सहेय क्षुधामपि सेयुवत् क्षुधामपि सेयुवत् सिंधुवत् श्यामगाधः सिंधुवत् श्यामगाधः मा पप्तं योषिदादौ मा पप्तं सिखिनि सेलभवत् भृंगवत् सारभागी सारभागी भूयासं किन्तु तद्वद्धनचयन भूयासं किन्तु तद्वद्धनचयन वशान्माहमीश प्रणेशम् वशान्माहनीस प्रणेशं स्नेहाद्व्याधात पुत्र प्रणयमृत कपोदायितो मा स्म भूयम् प्राप्तं प्राश्नन् सहेय क्षुधमपि श्रेयुवर्त् सिन्धुवत् स्यागाधः मा पप्तं योषिदादौ भृङ्गवर्तु सारभागे भूयासं किन्तु तद्वद्धनचयन वशान्माहमेष प्रणेशम् मा बध्यासं तरुण्या मा बध्यासं तरुण्या गज इव वसया नार्जयेयं धनौघम् गज इव वसया नार्जयेयं धनौघं हर्ता न्यस्तं हि माध्वीहर इव हर्ता न्यस्तं हि माध्वी हर मृगवन्मामुहं ग्राम्यगीतैः मृगवन्मामुहं ग्राम्यगीतैः नात्या सज्जेय भोज्ये नात्या सज्जेय बोध्ये झष इव बडिसे पिङ्गलावन् निरासः इव बडिसे पिङ्गलावन् सुप्यां भर्तव्ययोगात् सुप्यां भक्त्यवयोगात् कुरर इव विभो गुरर इव विभो सामिषो सामिषोर्नैर्नहन्यै मा भद्यासं तरुण्या गज इव वसया नार्जयेयं धनौघम् हर्तान्यस्तं हिं माध्वीहर इव मृगवन्मामोहं ग्राम्यगीतैः राम्य नात्या सज्जेय बोध्ये झष इव बडिसे पिङ्गळावण् सुप्याम् भर्तव्ययोगात् कुरर इव विभो सामिशोर्नैर्नहन्यै। वर्तेय त्यक्तमानः वर्तेय त्यक् मानः सुखमतिशिषुवन्निस्सहायश्चरेयम् सुखमतिशिषुवन् निःस्सहायच्छरेयम् कन्याया एकशेषो कन्या शेष वलय इव विभो इव विभो वर्जितान्योघोष वर्जिताघोष व्वित्तों नवबुद्ध्य पुदिवि नवबुद्धे पर क्ष्मा भृदाया न घोषं क्ष्मा भृदाय ना क्ष्मा भृदाया न घोषं गेहेष्वन्यप्रणीतेष्वहिरिव गेहे निवसान्युन्दुरोर्मन्दिरेषु निवसान्युन्दुरोन्मन्दिरेषु वर्ते य त्यक्तमानः सुखमतिशिसुवन्निस्सहायश्चरेयम् कन्याया एकशेषो वलय इव विभो वर्जितान्योन्यघोषः त्वचित्तो नावबुद्ध्यै परमिषु कृदिव क्ष्माभृदाय न मोषम् गेहेष्वन्यप्रणीतेष्वहिरिव निवसान्युन्दुरो मन्दिरेषु त्वय्येव त्वत्कृतम् त्वं क्षपयसि त्वय्येव तत्कृतं त्वं क्षपयसि जगदित्यूर्णनाभात् प्रतीयाम् जगदि चूर्णनाभात् त्वच्चिन्ता त्वत्स्वरूपम् त्वच्चिन्ता तत्स्वरूपम् कुरुत इति दृढम् पुरुत इति दृढम् शिक्षये पेषकारात् शिक्षये पेषकारात् विड्भस्मात्मा च देहो विड्भस्मात्मा च देहो भवति गुरुवरो यो विवेकं विरक्तिं भवति गुरुवरो ये विवेकं विरक्तिं धत्ते संचिन्त्यमानो दत्थे सञ्चिन्त्यमानो मम तु बहुरुजा पीडितोऽयं विशेषात् मम तु बहुरुजा पीडितोऽयं विशेषात् त्वय्येव तत्कृतं त्वं क्षपयसि जगदित्यूर्णनाभात् प्रतीयाम् चिन्तास्वरूपम् कुरुतैर्विदृढम् शिक्षये पे सकारात् बिड्भस्मात्मा रदेहो भवति गुरुवरो यो विवेकं विरक्तिं धत्ते सञ्चिन्त्यमानो मम तु बहुरुच पीडितोऽयं विशेषात् हि हि मे देहमोहं त्यज हि हि मे देहमोहं त्वज पवनपुराधीश यत् प्रेमहेतोः यत् यत्प्रेमहेतोः गेहे वित्ते कलत्रादिषु च देहेः वित्ते कलत्रादिषु च विवसितास्त्वत्पदं विस्मरन्ति विवसितास्त्वत्पदं विस्मरन्ति सोऽयं वह्ने सुनो वा सोऽयं वह्ने सुनो वा परमिह परतः साम्प्रतं पर् परमिह परतः प्रथं चाक्त्या त्यवशमत इतः तवसमत इतः कोऽपि न त्वत्पदाब्जे कोऽपि न तत्पदाब्जे देहमोहं त्यज पवनपुराधीस पुराधीश यत्प्रेमहेतोः गेहे वित्ते कलात्रादिषु च विवसितास्त्वत्पदं विस्मरन्ति सोऽयं वह्ने शृ वा परमिह परतः साम्प्रतम् चाक्षिकर्ण त्व विकर्षन्त्यवसमत इतः कोऽपि न त्वत्पदाब्जे दुर्वारो देहमोहो दुर्वारो देहमोः यदि पुनरधुना तर्हि निःशेषरोगान् यदि पुनरधुना तर्हि निःशेषरोगान् कृत्वा भक्तिं द्रढिष्ठां कुरु कृत्वा भक्तिं द्रुणिष्ठां कुरु तव पदपङ्केरुहे पङ्कजाक्ष तव पदपङ्केरुहे पङ्कजाक्ष नूनं नाना भवान् ते नूनं नानाभवां ते समधिगतमिमं मुक्तिदं विप्रदेहं समधिगतमिमं मुक्तिदं विप्रदेहं क्षुद्रेखा हन्त त मामाक्षिप क्षुद्रेहाहन्त ममाक्षिपा विषयरसे पाहि मान् मारुते स विषयरसे पाहि मां मारुते स दुर्वा... दुर्वारो देहमोहो यदि पुनरधुना तर्हि निःशेषरोगान् कृत्वा भक्तिं प्रतिष्ठाम् कुरु तव पद पङ्केरुहे पङ्कजाक्ष नूनं नाना ते समधिगतमिमं मुक्तिदं विप्रदेहं क्षुद्रेहा हन्त माक्षिप विषयरसे रसे पाहि मारुते स ఇరవై నాలుగు మంది గురువులు అను తొంభై మూడవ దశకము సమాప్తము నారాయణ నారాయణ గోవింద శ్రీమన్నారాయణ నారాయణ గోవింద నారాయణ నారాయణ గోవింద లక్ష్మీ నారాయణ గోవింద హరి ఓం